अस्तध्वपदे संजोदस्पदे सह वीर्यंकर भामहे अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय तद्वारा संक्षेम सिद्धि द्वारा यस्यामृण्यमिन्देयङ्गामश्वम्बरोषा नमः अश्वोर्वामृतमध्यामस्ते नाथ प्रबोधने श्रियं देवीमपक्वये श्रीर्महादेवशुदां कांसो अस्मामृण्यप्राकारमार्ध्राञ्जुलन्देन्द्रतान् पद्मे सदा पद्मवर्णान्तामिहोपक्वये श्रियं चन्द्रां प्रभासां सदाज्वलन्तीं श्रियं लोके देवदष्टावधारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सुधान्तावृणे आदित्यवर्णे तपसोत जातो वानास्पदस्थो वृक्षोद्बिल्वः तस्मान्तवधानदन्तमायान्तराया सवाक्ष्य लक्ष्मीः उपैतमा ओम महेभ्यो प्रदवेचं यज्ञं मे मिक्षता व्यवृधाम्ना भरेमभिः सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात् ओम या फलेरिया बलहपुष्पाया सूक्ष्मने बृहस्रोधास्थानमञ्जन्तुगुम्मसः लमृतत्वात्ने गन्धं परिकल्पयामि हमाकात्वात्ने पुष्पं कल्पयामि यं वायुतत्वात्ने धूपं परिकल्पयामि बृहस्पतिः द्रवन्देन्द्रस्याग्निश्चराष्ट्रन्दारयतां ध्रुवम् ॐ धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात् ॐ ओषधे संबन्धे सोमेन दाराज्ञा यस्मे करोति ब्राह्मः सगुन् राजन् वारयामसे ओम हिरण्
डिलीट नहीं करो फिर नहीं लेना ओके ना ओम ध्रुवाध्यो ध्रुवा पृथिवी ध्रुवं विश्वं मिदं जगतो ध्रुवाः पर्वता इमे ओम हिरण्यरूपस हिरण्यसन्द्रगवान्नवाच्छेद हिरण्यवर्णः हिरण्ययात्तर्योनेर्षिद्ध्या हिरण्यदादद्यन्नमस्मै सहिरत्नानि दाशुषे सुवासविधापकः तं भागं चित्रमीमहे ओषधसंवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुन् राजन् भारयामदे आकृष्णेधा वर्तमानो निवेशं समर्तञ्च हिरण्येन सुधारदेन देवो याद्भो नान्व्यपस्यन् ॐ अग्न्यन्धोतं वृणीमहे होतारं विश्वेश आस्ये किं सुकृतम् ओम पर्वदेवा विजाजलः इंद्रैवेह ध्रुवस्तिष्ठ इह राष्ट्रमुधारय अभिदिष्टप्रधन्यतः अधरे सन्तु शत्रवः इंद्रैवाह वृत्रः तिष्ठ अपः क्षेत्राणि सञ्जयन् इंद्रयेण वधेतरतो ध्रुवं ध्रुवेण हविषा तस्मै देवादिभ्रवन् अयं च ब्रह्मणस्पतिः अयं मुहूर्तस्मुहूर्तोऽस्तु एतस्मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत अनुकूल्यता बलसिद्धिरस्तु ओम तदेव लग्नं तदनं तदेव धाराबलं चन्द्रबलं तदेवाः विद्याबलं दैवबलं तदेव लक्ष्मीपते गृहो स्मरामि ఏమండి ఆ కూష్మాండని కొట్టండి कूष्मांड देवता गच्छ कूष्मांडफलं मोक्ष्वा यजमानस्याः मां रक्ष आयुकर्ता पुष्टिकर्ता दुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता ऐश्वर्यकर्ता आरोग्यकर्ता कल्याणकर्ता भवानेन कूष्मांड महाधने धनं मेषुदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं सश्वाजाभिगोरधं प्रजानां भवद्माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रयमेश्वरे ओम हिरण्यभात्रमधो आभूर्णन्ताद्भ्योसानिधि एकधां ब्रह्मणपहरति एकदविजमानाय आयुस्तेजो दधाति मंगलनीराजन देवेंद्र शुद्धाचरण समर्पयामि नमस्करोमि नमस्कारान् समर्पयामि माता महाराज्ञी की जय जय सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते वास्तो अश्वदे प्रतिहानि अस्मान् च वेषो नमेव भवानः यत्वे महे प्रदन्नो जस्वन्न एतदश्वदे आयतनवान् भवते शक्रप्रविद्वामृतः तमेवं विद्वान् अमृतः भवते नान्यपन्था अयनाय विद्यते राजाधिराजाय प्रसय्य साहिने नमा वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मक्ष्यं
कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। ओम स्वस्ति स्वाम्राज्यं भौज्यं स्वराज्यं वैराज्यं पारमेष्ट्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या ईशाः सार्वभौमः सार्वायुषः आन्धाता परार्तात् पृथिव्यै समन्तपर्यन्ताय एकरानिदे नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातु महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु। शेषवस्त्रधारण मुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु। नीलतो यदमध्यश्च दिद्दिल्लेके वपास्वरः नीवारशोकमर्तन्वे पीताभा हलो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यो कामेश्वरो वै श्रवणो ददातु कुबेराज वै श्रवणाय महाराजाय नमः। ओम स्वस्ति ओम तदात्मा ओम तत्सत्यम ओम तत्सर्वम ओम तत्पुरो नमः। अंतश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वहिर्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः सन्तताप आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरो ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्य पृथिवी सस्यशालिनी देशोऽयं शोभरहिता ब्राह्मणाः सन्तु निर्भया अपुत्राः पुत्रिणः सन्तु सौत्रिणः। लोककल्याणमस्तु सर्वे जनाः सुखिनो भवन्तु सर्वव्याधि निवारण सिद्धिरस्तु संकल्पित कार्य सिद्धिरस्तु। తెలంగాణ మహాతల్లి సంపూర్ణ అనుగ్రహ సిద్ధిరస్తు తదాస్తు విజయోస్తు। ఓం యో వైతాం బ్రహ్మణో వేద అమృతేన భృతాం పురీం తస్మై బ్రహ్మ చ ఆయుం కీర్తిం ప్రజాం దదుః భాగధేయేనైవైనం ప్రణయతి బ్రాహ్మణ ఆరుషేయ బుద్ధరేతు బ్రాహ్మణో వై సర్వా దేవతాః సర్వాభిరేవైనం దేవతాభిరుద్ధరతి యావతేర్వై వసంతి तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यानाश्लीलं कीर्तये देता एव देवता प्रीणाति शतमानं भवति शतायुः पुरुषस्य देवेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठति यजमानस्य अस्य इष्टकाम्यसिद्धिरस्तु तदास्तु शीघ्रमेव राष्ट्र अभिवृद्धि प्राप्तिरस्तु तदास्तु यजमानस्य गोत्राभिवंशाभिवृद्धिरस्तु तदास्तु लोका समस्ता सुखिनो भवन्तु।